संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतमस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्यविभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां संस्कृतकाव्यशास्त्रान्तर्गतम् अलङ्कारसिद्धान्तमधिकृत्य व्याख्यानं करोमि। साहित्यशास्त्रस्य विकासयात्रायां कालक्रमेण षट्सिद्धान्ताः सम्प्रदायाः पक्षाः वा प्रादुर्भूता, यथा रससिद्धान्तः, अलङ्कारसिद्धान्तः, रीतिसिद्धान्तः, ध्वनिसिद्धान्तः, वक्रोक्तिसिद्धान्तः, औचित्यसिद्धान्तश्चेति। काव्यस्य सर्वप्रधानतत्त्वं किम् उत वा काव्यस्य आत्मतत्त्वं किम्? अर्थात् काव्यस्य यानि तत्त्वानि सन्ति तेषु तत्त्वेषु तत्तत्त्वं किमस्ति, यत्तत्त्वं सर्वप्रधानं, यच्च तत्त्वं काव्यस्य आत्मपदे अलङ्कर्तुं समर्थो अस्ति इति जिज्ञासायामेव एते षट्सिद्धान्ताः आविर्भूताः। भरतमनु अनेकैर आचार्यैर अनुसन्धानं विहितं यत् काव्यस्य सर्वप्रधानतत्त्वम् उत वा काव्यस्य आत्मतत्त्वं किमस्ति, यत् प्रति सहृदयजनाः तथाविधम् आकर्षणमनुभवन्ति, काव्यानन्दं च आस्वादयन्ति। येन आचार्येण यत् काव्याङ्गं प्रति तथाभूतम् आकर्षणमनुभूतं तेन तदेव तत्त्वं काव्यस्य आत्मतत्त्वम् अङ्गीकृतं स्वीकृतं च। तस्य तत्त्वस्य तेन आचार्येण स्वस्वकाव्यशास्त्रीयग्रन्थे विस्तरेण तत्र समालोचना कृता। तत्र ये षट्सिद्धान्ताः षट्प्रस्थानानि वा प्रसिद्धानि सन्ति साहित्यशास्त्रे, तेषु रससिद्धान्तः सर्वप्रथमः। भरतमुनिना प्रवर्तितो अयं रससिद्धान्तः। तदनु अलङ्कारसिद्धान्तस्य आविर्भावः। भामह दण्ड्यूदभटादिभिः प्रवर्तितः अलङ्कारसिद्धान्तः। तदनन्तरम् आचार्यवामनस्य कालः। आचार्यवामनेन रीतिरात्मा काव्यस्य इत्युक्त्वा रीतिसिद्धान्तस्य स्थापना साहित्यशास्त्रे कृता। तत्पश्चात् ध्वनियुगः प्रारभ्यते साहित्यशास्त्रे। तस्मिन् युगे आनन्दवर्धनाचार्यस्य वैशिष्ट्यं सर्वथा प्रथितम् अस्ति। आनन्दवर्धनाचार्येण ध्वन्यालोके ध्वनिसिद्धान्तस्य स्थापनं कृतम्, अर्थात् ध्वनिरेव काव्यस्य आत्मा इति तेषां पक्षः। तत्पश्चात् आचार्यकुन्तकस्य समयः। कुन्तकाचार्येण स्वकाव्यशास्त्रीयग्रन्थे वक्रोक्तिजीविते वक्रोक्तिसिद्धान्तस्य स्थापना कृता। तन्मते वक्रोक्तिरेव तत्तत्त्वमस्ति यत् काव्यस्य जीवातुभूतं विद्यते, अतः वक्रोक्तिसिद्धान्तः स्थापितः। तत्पश्चात् आचार्य क्षेमेन्द्रेण प्रतिपादितः औचित्यसिद्धान्तः। स्वग्रन्थे औचित्यविचारचर्चायां तेन औचित्यसिद्धान्तस्य प्रतिष्ठापनं कृतम्। एतेषु षट्सिद्धान्तेषु द्वितीयः सिद्धान्तो वर्तते अलङ्कारसिद्धान्तः। अलङ्कारसिद्धान्तस्य प्रतिष्ठापकः आचार्यः भामहाचार्यः अस्ति। भामहाचार्येण स्वग्रन्थे काव्यालङ्कारे न कान्तम् अपि निर्भूषं
विभाति वनिताननम् इत्युक्त्वा काव्येषु सर्वेषु तत्त्वेषु अलङ्कारतत्त्वस्य सर्वतोभावेन महत्त्वम् अङ्गीकृतम्। भामहाचार्यप्रतिपादितः मार्गः आचार्यदण्डिना उद्भटेन च समर्थितः पल्लवितः पुष्पितश्च। यथा चोक्तं दण्डिना स्वग्रन्थे काव्यादर्शे काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते। अर्थात दण्डिनः मते काव्येषु ये शोभाकर धर्माः सन्ति, ये पदार्थाः शोभां सम्पादयन्ति, ते सर्वे पदार्थाः तानि सर्वाणि तत्त्वानि अलङ्कारपदवाचकानि सन्ति इति। अतः पाठेऽस्मिन् अलङ्कारसिद्धान्तस्य विश्लेषणं व्याख्यानं च अत्र प्रस्तौमि। अलङ्कारसिद्धान्तस्य आविर्भावः। रससिद्धान्तमनु द्वितीयस्थानम् अलङ्कारसिद्धान्तो भजते। काव्यसमालोचनायाः प्रारम्भिके युगे काव्यस्य प्रमुखं सौन्दर्याधायकं तत्त्वम् अलङ्कार एव सम्मतं विद्वद्भिः। तेषु भामः दण्डूदभटादयः प्रमुखाः सन्ति। आचार्याः मुख्यतमं सहृदयाकर्षकम् आह्लादजननं तत्त्वम् अलङ्कारं स्वीकृतवन्तः। शब्दार्थशरीरं तावत् काव्यं, शब्दार्थालङ्करणसमर्था अलङ्कारा एव काव्यस्यात्मा इति तेषां विचारः। काव्यसमालोचनाविधायिनी गुणावगुणपरीक्षाकारिणी च विद्या प्रथमं तावदलङ्कारशास्त्रनाम्ना विद्वद्भिरभिहिता। प्राचीनकाले विद्यायाः अस्याः नामेदं प्रचलितम् आसीत्। प्राचीनाचार्याः भामः दण्ड्यूदभट रुद्रटादयः काव्येषु अलङ्काराणां सर्वतोभावेन महत्त्वं प्रतिपादितवन्तः। यद्यपि काव्यसमालोचनायां रस गुण रीति वृत्ति ध्वनि पदशय्या शब्दपाकालङ्कारादीनां सर्वेषां तत्त्वानां सन्निवेशो विद्यते, तथापि प्राधान्येन व्यपदेशाः भवन्ति इति नयेन काव्येषु अलङ्कारतत्त्वस्य प्राधान्यात् इयं विद्या अलङ्कारशास्त्राभिधानेन प्रथिता बभूव। प्रतापरुद्रसुभूषणग्रन्थस्य रत्नापणटीकायां तथ्यमिदम् इत्थं प्रतिपादयति मल्लिनाथसुतः कुमारस्वामी। यद्यपि रसालङ्काराद्य अनेक विषयमिदं शास्त्रं, तथापि छत्रिन्यायेन अलङ्कारशास्त्रम् उच्यते। काव्यशास्त्रस्य इतिहासे रससिद्धान्तपश्चात् अलङ्कारसिद्धान्तेव प्रामुख्यं भजते। भामः दण्डूदभटादयः आचार्याः रसं प्राधान्येन नाट्यविषयं मत्वा अन्येषु काव्येषु अलङ्काराणां प्राधान्यं प्रकल्पितवन्तः। काव्येषु अलङ्कारा एव अङ्गित्वेन प्राधान्येन च प्रतिपाद्य तैः रसादयो अलङ्काराणाम् अङ्गरूपेण उपकारकरूपेण च साधिताः। यथा चोक्तं भामहेन न कान्तमपि निर्भूषं विभाति वनिताननम्। अर्थात् सुन्दरमपि ललनामुखं भूषणैर्विना यथा न शोभते, तथैव सरसकाव्यस्य शोभा अलङ्कारेरेव सम्पाद्यते। रसभावादीनाम् अन्तर्भावो अलङ्कारेषु एव स्वीकृत्य असौ काव्येषु अलङ्काराणाम् अङ्गित्वं रसानां च अङ्गभावं प्रतिपादितवान्। भामहानन्तरं प्रायशः सर्वे आचार्याः काव्येषु अलङ्कारतत्त्वस्य प्राधान्यं तावत् कालपर्यन्तं स्वीकुर्वन्तो दरीदृश्यन्ते यावत् आनन्दवर्धनो ध्वनितत्त्वं साहित्यशास्त्रे प्रतिष्ठाप्य तं ध्वनिं काव्यस्यात्मत्वेन न संस्थापितवान्। इत्थमलङ्कारवादिभिराचार्यैः काव्येषु अलङ्कारतत्त्वस्य प्राधान्यं प्रतिपादितं। काव्येषु सौन्दर्यस्य रमणीयतायाश्च सर्वाण्येव तत्त्वानि अलङ्कारपदवाचकानि भवन्ति इति तेषां मतम्। अर्थात् अलङ्कारपक्षस्य ये आचार्याः सन्ति तेषां मतम्। अतएव काव्यशास्त्रस्य विविधतत्त्वेषु अलङ्कारतत्त्वम् अतिमहत्त्वपूर्णम् इति। काव्यसमालोचनोपक्रमो अलङ्कारविवेचनप्रभवः। अलङ्काराश्च काव्यस्य अनिवार्योपकरणानि, तत्र च प्रमुखानि सौन्दर्याधायकतत्त्वानि परिगणितानि सन्ति। अलङ्काराणां समुचितगहन मीमांसाकरणाद् वक्रोक्त्यलङ्कारस्य समुद्भवो बभूव, तस्माच्च वक्रोक्तिसम्प्रदायः प्रावर्तत। अनेके अलङ्कारा वाच्यादतिरिक्तं कञ्चित् अन्यमर्थमपि बोधयन्ति, यथा दीपकपर्यायोक्ततुल्ययोगिता समासोक्ति अप्रस्तुतप्रशंसादयो अलङ्काराः। अयम् अन्यो अर्थः
प्रतीयमान एव यस्माच्च ध्वनिसम्प्रदायः प्रावर्तत। एवञ्च काव्यसमालोचना सिद्धान्तानां मूलकारणम् अलङ्कार एव। अतः समालोचना विद्यायाः शास्त्रस्य च अलङ्कारशास्त्रमिति नामकरणं समुचितम् एव प्रतीयते। अलङ्काराणां विकासः भूषणार्थक अलंपूर्वकात् क्रिधातोः अलङ्क्रियते अनेन अलङ्करोति वा इति निर्वचने करणे भावे वा अर्थे घञ् प्रत्यये सति अलङ्कारपदं निष्पद्यते। भावे तु अलङ्कृतिर अलङ्कारः इति काव्यसौन्दर्यपदवाचकम् एव। अस्मिन् अर्थे शब्दोऽयं व्यापकत्वं धारयति। यथोक्तं वामनाचार्येण अलङ्कृतिरलङ्कारः करणव्युत्पत्त्या पुनः अलङ्कारशब्दोऽयम् उपमादिषु वर्तते। यद्यपि वेदब्राह्मणोपनिषद्निरुक्त व्याकरणग्रन्थेषु अलङ्कारनिर्वचनसङ्केतः प्राप्यते, उदाहरणानि च उपलभ्यन्ते, तथापि तदानीन्तनयुगे कश्चित् अलङ्कारशास्त्रीयो ग्रन्थः आसीत् इति निश्चितरूपेण कथयितुं न शक्यते। साहित्यशास्त्रीग्रन्थेषु सौन्दर्याभिधायकत्वरूपेण अलङ्कारपदप्रयोगः सुस्पष्टरूपेण भरतमुनिविरचिते नाट्यशास्त्रे दृश्यते। भरतकृतनाट्यशास्त्रमेव प्राचीनतमो ग्रन्थः यत्र अलङ्काराणां शास्त्रीयं विवेचनं विद्यते। तत्र चत्वारो अलङ्काराः निरूपिताः नाट्यशास्त्रे, यथा उपमारूपकं चैव दीपकं यमकं तथा अलङ्कारास्तु विज्ञेयः चत्वारो नाटकाश्रयः। अलङ्काराणां परिभाषा काव्येषु च तेषां वैशिष्ट्यं। यद्यपि प्रथमं तावद् आचार्यभरतेनैव नाट्यशास्त्रग्रन्थे काव्येषु अलङ्कारतत्त्वस्य समीक्षा कृता, परं रससिद्धान्तस्य प्रतिष्ठाता असौ अलङ्कारतत्त्वस्य प्राधान्यं न तथा स्वीकृतवान् यथा रसतत्त्वस्य, अतएव रसवादी असौ। तदनन्तरं भामहे प्रथमः आचार्यः, यो न केवलं काव्येषु अलङ्कारतत्त्वस्य प्राधान्यं स्वीकृतवान्, अपि तु अलङ्कारतत्त्वे एव काव्यस्य अन्येषां तत्त्वानाम् अन्तर्भावमपि स्थापितवान्। तेन रसायतत्त्वान्यपि अलङ्कारेषु परिगण्य रसपदाद्यलङ्कारनाम्ना प्रतिपादयामास। अनेन निर्णीयते यत् असौ अलङ्कारवादी आचार्यः अलङ्कारसिद्धान्तस्य प्रतिष्ठापकश्च आसीत्। भामह आचार्यस्य अलङ्कारविषयकं मतम्। अलङ्कारसिद्धान्तस्य प्रथमः आचार्यो भामहे वर्तते। तन्मते काव्येषु चारुता, सौन्दर्यं, रमणीयता च अलङ्कारत्वेनैव आगच्छति। अतो अलङ्कारा एव काव्येषु प्राधान्येन सौन्दर्याधायकानि तत्त्वानि सन्ति। यथा सुन्दरम् अपि कान्तम् अपि कामिनी मुखं भूषणैर्विना न शोभते न विभाति, तथैव अलङ्कारान् विना काव्यानि न शोभन्ते। अतः काव्येषु अलङ्कारो अनिवार्य एव। यथोक्तं तेन न कान्तमपि निर्भूषं विभाति वनिताननम् इत्यनेन काव्यस्य सर्वस्वम् अलङ्कृतिर् इति अङ्गीकरोति भामः। काव्यात्मविषयकः प्रश्नो न आसीत् तत्समक्षम्, अतः तेन काव्यात्मविमर्शो न कृतः। किञ्च अलङ्काराः काव्यशोभाकरत्वेन काव्यस्य सर्वाधिकं सौन्दर्याधायकं तत्त्वमिति निर्धारितं भामहेन। शब्दार्थौ सहितो काव्यमिति व्याहरता भामहेन काव्येषु अलङ्कारस्य प्रामुख्यं प्रदर्शितं। यथा लोके विविधैरलङ्कारैः वनिताननं विभूष्यते, तथैव उपमाद्यलङ्कारैः काव्यसौन्दर्यं वर्धते। काव्यशोभाधायकाः धर्माः शब्दनिष्ठार्थनिष्ठाश्च अलङ्काररूपेण परिगृह्यन्ते। यत्र शब्दनिष्ठधर्माः शब्दालङ्कारत्वेन, अर्थनिष्ठधर्माश्च अर्थालङ्कारत्वेन अङ्गीक्रियते। उभयस्यास्ति काव्यचारुत्वसम्पादने योगः। अर्थात् शब्दनिष्ठसौन्दर्यं शब्दालङ्कारैरागच्छति, अर्थनिष्ठसौन्दर्यं च अर्थालङ्कारैरागच्छति। भामहेन अलङ्कारशब्देन काव्यगतसकलविषयबोधकता इति स्वीक्रियते। शब्दार्थवक्रता युतोक्तिरेव अलङ्कारः इति अस्ति भामह कृता अलङ्कारपरिभाषा। यथा वक्राभिधेय शब्दोक्तिरिष्टा वाचाम् अलङ्कृतिः, वाचां वक्रार्थशब्दोक्तिर् अलङ्काराय कल्पते। भामह मते वक्रोक्तभावे न विद्यते क्वचिदपि अलङ्कारः, अर्थात् वक्रोक्तिं विना न भवति अलङ्कारसत्ता। यथा सैषा सर्वत्र वक्रोक्तिर् अनया अर्थो विभाव्यते, यत्नोऽस्यां कविना कार्यः को अलङ्कारो अनया विना। अथ च इयं वक्रोक्तिः अतिशयोक्तेरभिन्ना अस्ति, अर्थात् द्वयेऽपि अभिन्नत्वं भजते। लोकोत्तरत्वात् इयम् अतिशयोक्तिर् अतिरमणीया भवति। अथ च अलङ्काराः अनयैव निष्पाद्यन्ते। यथा निमित्ततो वचो यत्तु लोकातिक्रान्तगोचरं
मन्यन्ते अतिशयोक्तिं ताम अलङ्कारतया यथा काव्यालङ्कारः। इत्थं भामह मतेन काव्यस्य सारभूतं तत्त्वम् अस्ति अलङ्कारः। शब्दार्थशरीरं काव्यं शब्दार्थभूषणेनैव विच्छितिविशेषं जनयति। अलङ्कृतिरहितस्य अकाव्यत्वम् उद्घोषयता तेन रसादीनां परिग्रहणं रसपदाद्यलङ्कारेषु क्रियते। भामह कृतः काव्यशास्त्रीयो ग्रन्थो विद्यते काव्यालङ्कारः। ग्रन्थोऽयं षट्परिच्छेदेषु विभक्तो अस्ति, यस्मिन् अलङ्कारपक्षस्य व्याख्या भामहेन कृता अस्ति। दण्डिनो मतम्। भामहेन प्रवर्तितोऽयम् अलङ्कारसिद्धान्तः उत्तरवर्तीभिरालङ्कारिकैः परिष्कृतः परिवर्धितश्च। तेषु आचार्येषु दण्डिनः स्थानं महत्त्वपूर्णम् अस्ति। दण्डिना विरचितः काव्यादर्शः साहित्यशास्त्रपरम्परायां विशिष्टं स्थानं भजते। आचार्यो दण्डी काव्यशोभासम्पादकानाम् अलङ्काराणामेव प्राधान्यं समुद्घोषितवान्। अनेन न केवलं रसादीनाम् अन्तर्भावो रसपदाद्यलङ्कारेषु क्रियते, अपितु सन्धि सन्ध्यङ्ग वृत्ति वृत्त्यङ्गादीनामपि निबन्धनम् अलङ्कारतया एव क्रियते। तेनोद्घोषितं यत् काव्येषु येन येन तत्त्वेन सौन्दर्यस्यागमनं शोभासंवर्धनं शोभासम्पादनं च जायते तानि सर्वाणि तत्त्वानि अलङ्कारपदवाचकान्येव इति डिण्डिमः घोषः आचार्यदण्डिनः। यथा च उच्यते तेन काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते ते च अद्यापि विकल्प्यन्ते कस्तान् कातर्ष्ण्येन वक्ष्यति। काव्येषु शोभादायकत्वात् रसादीनामपि ग्रहणं रसपदाद्यलङ्कारान्तर्गतमेव क्रियते। यथोक्तं दण्डिना प्रेयः प्रेतराख्यानं रसपदरसपेशलम् ऊर्जस्विरूढाहङ्कारं युक्तोत्कर्षं च तत्त्रयं। काव्येषु शोभाकरत्वात् अन्येऽपि काव्यगतधर्माः सन्धि सन्ध्यङ्ग वृत्ति वृत्त्यङ्गादयो अपि अलङ्कारत्वेनैव स्वीक्रियन्ते दण्डिना। यथा यच्च सन्ध्यङ्ग वृत्त्यङ्ग लक्षणाद्यगमान्तरे व्यावर्णितमिदं चेष्टम् अलङ्कारतयैव नः। अनेन निष्पद्यते यत् काव्यस्य जीवातुभूतं तत्त्वम् अलङ्कार एव च दण्डिनो मतं। परवर्तिकाले आचार्यदण्डिनः प्रभावो भोजराजस्य ग्रन्थे शृङ्गारप्रकाशे स्पष्टरूपेण परिलक्ष्यते। तत्र भोजराजश्चिन्तनमपि अलङ्कारतत्त्वसन्दर्भे तथैव अस्ति यथा अत्र दण्डिना काव्यादर्शे प्रतिपादितम्। उद्भटाचार्यस्य पक्षः। उद्भटाचार्यविरचितो ग्रन्थो विद्यते काव्यालङ्कारसारसङ्ग्रहः। ग्रन्थेऽस्मिन् तेन काव्येषु अलङ्काराणां प्राधान्यं प्रतिपादितं। तेन अलङ्कारसामान्यस्य लक्षणं तु न कृतं, परं शोभादायकत्वेन अलङ्कारः एव सर्वप्रधानतत्त्वमिति स्वीक्रियते। रसादयः तेन रसवद्प्रेय ऊर्जस्वी समाहिता अलङ्कारेषु अन्तर्भाविताः। स्वग्रन्थे अलङ्काराणां सविस्तरं विवेचनं तथ्यस्यास्य प्रमाणमस्ति यत् ते अलङ्कारवादिनः सन्ति। वामनाचार्यस्य मतम्। रीतिं काव्यस्यात्मानं प्रतिपादयन्नपि वामनाचार्यः काव्यस्युपादेयतां सौन्दर्यरूपालङ्कारेणैव स्वीकृतवान्। तन्मते काव्यसौन्दर्यमेव अलङ्काररूपः। वामनाचार्यस्तु विलक्षणमेव मतं दृश्यते। तेनोक्तं सौन्दर्यम् अलङ्कारः। काव्यं ग्राह्यम् अलङ्कारात् सौन्दर्यम् अलङ्कारः स च दोषगुण अलङ्कार हानादानाभ्याम्। अर्थात् काव्यसौन्दर्यमेव अलङ्काररूपः। यद्यपि काव्येषु शोभा गुणैर उत्पद्यते, परं तस्याः अतिशयत्वम् अलङ्कारैरेव निष्पद्यते। यथा च उक्तं तेन काव्यं ग्राह्यम् अलङ्कारात् सौन्दर्यम् अलङ्कारः स दोषगुणालङ्कार हानादानाभ्यां। काव्यशोभायाः कर्तारो धर्मागुणाः तदतिशयहेतवस्तु अलङ्काराः। वस्तुतः काव्यस्योपादेयता अलङ्कारादेविति वामनस्याभिमतं। काव्यालङ्कारसूत्राणि वामनाचार्यविरचितो ग्रन्थोऽस्ति। रुद्रटाचार्यस्य मतम्। अलङ्कारसिद्धान्तस्य विकासे रुद्रटाचार्यस्यापि महत्त्वपूर्णम् अवदानम् अस्ति। तेन विरचितो ग्रन्थो अस्ति काव्यालङ्कारः। ग्रन्थेऽस्मिन् काव्ये अलङ्कारतत्त्वस्य प्राधान्यं स्वीक्रियते तेन। तत्र सर्वप्रथमम् अलङ्कारान् वैज्ञानिकरीत्या विविधवर्गेषु विभिज्य तेषां वैशिष्ट्यं रुद्रटेन प्रकाशितं। तत्र अलङ्काराः तेन चतुर्षु वर्गेषु विभक्ताः। यथा वास्तव, औपम्य, अतिशय, श्लेषाः। अत्र वास्तववर्गे 23 अलङ्काराः, औपम्यवर्गे 21 अलङ्काराः, अतिशयवर्गे 12 अलङ्काराः, श्लेषवर्गे च एक एव अलङ्कारो गण्यते। एवं रुद्रटेन
सप्तपञ्चाशत् अलङ्काराः परिगणिताः सन्ति काव्यालङ्कारे। इत्थमलङ्कारवादिनां मतानुसारम् अलङ्कारः काव्यस्य शोभा अपि वर्तते, शोभाकरधर्मो अपि च। अलङ्कारेणैव काव्यार्थे लोकोत्तरसौन्दर्यो न मिलनं जायते। अतएव अलङ्कारवादिभिः काव्येषु अलङ्काराणाम् उपादेयत्वम् अनिवार्यत्वं च प्रतिपादितं। काव्ये यदपि सौन्दर्यं दृश्यते तत्सर्वम् अलङ्कारनिष्पन्नमेव इति अलङ्कारवादिनां पक्षः। भामहम् अनुसृत्य अन्येपि अलङ्कारपक्षपातिनः आचार्याः स्वस्वग्रन्थे अलङ्काराणां विशदं विवेचनं कृतवन्तः। अथ च काव्येषु अलङ्काराणाम् अनिवार्यतया स्थितिः तैः प्रतिपादिताः। रुद्रटेन भावनाम्नि अलङ्कारे सर्वस्यापि प्रतीयमानार्थस्य विधाय अलङ्कार एव काव्यस्य प्राणत्वेन निर्धारितः। अतएव आचार्य रुय्यकः स्वग्रन्थे अलङ्कारसर्वस्वम् इत्यस्मिन् ग्रन्थे कथयति यत् इह तावद् भामहोद्भट प्रभृतयः चिरन्तन अलङ्कारिकाः प्रतीयमानार्थं वाच्योपसकारकतया अलङ्कारपक्षनिक्षिप्तं मन्यन्ते। रुद्रटेन तु भावालङ्कारो वाच्योपसकारकत्वेन उक्तः, उत्प्रेक्षा तु स्वयमेव प्रतीयमाना कथिता। रसवत् प्रेयः प्रभृतौ तु रसभावादिर्वाच्यशोभा हेतुत्वेन उक्तः। तदित्थं त्रिविधम् अपि प्रतीयमानम् अलङ्कारतया ख्यापितमेव। वामनेन तु सादृशनिबन्धनाया लक्षणायाः वक्रोक्त्यलङ्कारत्वे ब्रुवता कश्चित् ध्वनिभेदो अलङ्कारतयैव उक्तः। केवलं गुणविशिष्ट पदरचनात्मिका रीतिः काव्यात्मत्वेन उक्ता। उद्भटादिभिस्तु गुणालङ्काराणां प्रायशः साम्यमेव सूचितं। तदेवम् अलङ्काराः एव काव्ये प्रधानम् इति प्राच्यानां मतम् इति अलङ्कारसर्वस्वकारस्य कथनम्। इत्थं प्राच्यानां सर्वेषाम् आचार्याणां मतम् अलङ्कारसर्वस्वकारेण रुय्यकेन स्वग्रन्थे अलङ्कारसर्वस्वे निरूपितं। वस्तुतः आनन्दवर्धनात् प्राचीनाः आचार्याः काव्येषु अलङ्काराणामेव प्राधान्यं स्वीकुर्वन्ति स्म। अलङ्कारादन्यः कश्चन अलङ्कार्यो अस्ति इति तैर्नाङ्गीकृतः। यत्र काव्ये रसो अस्ति तत्र स रसवदलङ्कारः इति तेषां मतम्। उपर्युक्त विवेचनेन निष्पद्यते यदलङ्कारवादिभिराचार्यैः काव्येषु अलङ्कारस्य प्राधान्यं स्वीकृतं। ते काव्येषु अलङ्कारमेव आङ्गिनं प्रतिपाद्य तं महत्तमं तत्त्वं प्रत्यपादयन्। भामह, दण्डोद्भट, रुद्रट, वामनादयः आचार्याः रसस्य प्राधान्यमुपेक्ष्य अलङ्काराणां प्रामुख्यम् अङ्गीकृतवन्तः। तैरलङ्कारा एव काव्यसर्वस्वम् इत्यपि उद्घोषितम्। अलङ्कारसिद्धान्तानुसारं काव्यानां सङ्घटको शब्दार्थो स्तः। काव्यशरीरमेव अलङ्कारैरेव अलङ्क्रियते। अलङ्काराः काव्यसौन्दर्यस्योत्कर्षहेतवः काव्यशोभादायकधर्माश्च सन्ति। चमत्कृतिं च आदधति। सौन्दर्यचमत्कृतिपूर्णे च काव्ये काव्यत्वं सन्निहितं भवति। सौन्दर्यविहीनं काव्यम् अकाव्यमेव। तत्र शब्दनिस्सौन्दर्यं शब्दालङ्कारैः, अर्थनिस्सौन्दर्यं च अर्थालङ्कारैः समुत्पद्यते। अलङ्कारजन्यचारुत्वेनैव शब्दार्थयोः साहित्यं काव्यम् उच्यते। अतः काव्येषु रसगुणरीतिवृत्तिध्वनिप्रभृतयः सर्वे पदार्थाः अलङ्कारपदवाचकाः एव। काव्यसौन्दर्याधायकत्वात्, काव्यसौन्दर्यसम्पादकत्वात्, काव्यसौन्दर्यधर्मत्वाच्च। एतदर्थम् अलङ्कार एव काव्यस्य आत्मस्थानीयं तत्त्वम् अस्ति। काव्यसौन्दर्यसम्पादकत्वात् इति अलङ्कारवादीनां पक्षः। इदानीम् अन्यसिद्धान्तवादीनां मते अलङ्कारतत्त्वम्। अलङ्कारप्रस्थानात् इतरे ये आचार्याः सन्ति ते अपि स्वस्वग्रन्थे अलङ्कारतत्त्वस्य महत्त्वं सर्वतोभावेन प्रतिपादितवन्तः। तत्र आनन्दवर्धनाचार्येण स्वीये ध्वन्यालोकनाम्नि ग्रन्थे ध्वनिसिद्धान्तः प्रतिपादितः। तेन काव्ये अलङ्काराणाम् एकछत्रं साम्राज्यम् अपसार्य काव्यस्यात्माध्वनिरिति स्वकीयं मतं प्रतिपादितं। परं कथमपि एतन्नैव वक्तुं शक्यते यत् तेन अलङ्काराणां महत्त्वं कदापि न्यूनीकृतम्। अलङ्काराणां रक्षणं तेन इत्थं कृतं। तमर्थम् अवलम्बन्ते ये अङ्गिनं ते गुणाः स्मृताः, अङ्गाश्रितास्तु अलङ्काराः मन्तव्याः कटकादिवत्। काव्ये रसो अङ्गी, शब्दार्थो च अङ्गम्। गुणाः रसस्य साक्षादुपकारकाः भवन्ति, अतएव ते रसस्य स्थिरधर्माः सन्ति। किन्तु अलङ्काराः शब्दार्थयोर्माध्यमेन रसोत्कर्षकाः भवन्ति, अर्थात् ते परम्परया रसम् उत्कर्षयन्ति। अतएव अस्थिरा धर्माः सन्ति अलङ्काराः।
यत्र रसो भवति तत्र गुणापि भवन्ति। आनंदवर्धन मते यस्य अलंकारस्य प्रयोगो रसाक्षिप्ततया क्रियते अपि च यो बिना पृथग् यत्नेन निष्पन्नो भवति स एव अलंकारो ध्वनिकाव्ये अभिमतो अस्ति। अलंकाराः रसाभिव्यक्तौ उपयोगिनो भवन्ति। औचित्यानुरूपं यदि अलंकाराणां योजना क्रियते तर्हि सर्वोऽपि अलंकारवर्गो ध्वनेरभिव्यक्तो उपयोगी च भवति। काव्यमीमांसाकारेण राजशेखरेण सप्तम वेदांगरूपेण अलंकारः प्रतिष्ठापितो यथा च तेनोक्तं काव्यमीमांसायाम् उपकारकत्वात् अलंकाराः सप्तमम् अंगम् इति यायावरीयः। ऋते च तत्स्वरूप परिज्ञानाद् वेदार्थानावगतेः अलंकारज्ञानेनैव काव्यार्थस्योन्मीलनं भवति। कुन्तकाचार्येण वक्रोक्तजीविते काव्यस्वरूप निर्धारणावसरे अलंकाराणां महत्त्वं स्फुटीकृतम्। उक्तं च तत्र अलंकृतिरलंकार्यम् अपोधृत विवेच्यते तदुपायतया तत्त्वं सालंकारस्य काव्यता। सालंकारस्यैव शब्दार्थयुगलस्य काव्यता भवति इति प्रतिपादयन् स काव्येषु अलंकाराणां महत्त्वं स्वीकरोति। औचित्य सिद्धान्तस्य प्रतिष्ठापकाचार्यस्य क्षेमेन्द्रस्य मते औचित्यमभिलक्ष्य कृतो अलंकार प्रयोगः काव्ये महत् सौन्दर्यमुद्भावयति। भोजराजेन काव्यशोभा करत्वमेव अलंकारस्य सामान्यलक्षणम् इति कथितं। गुणरसादयो अपि काव्यशोभाकरत्वेन अलंकाराः एव। अतएव भोजराजः त्रिविधम् अलंकारवर्गं स्वीकरोति। यथा हि त्रिविधः खलु अलंकारवर्गः वक्रोक्तिः स्वभावोक्तिः रसोक्तिश्चेति। तत्र उपमाद्यलंकार प्राधान्ये वक्रोक्तिः, श्लेषादिगुण प्राधान्ये स्वभावोक्तिः, विभावानुभव विचारे संयोगात्तु रसनिष्पत्तौ रसोक्तिर इति भोजराजस्य अभिमतम्। इत्थं परिलक्ष्यते यत् भोजराजः तानि सर्वाणि तत्त्वानि अलंकारपदवाचकानि स्वीकरोति यैः काव्येषु सौन्दर्यस्यागमनं भवति। प्रतिभाति यत् भोजराजो अलंकारसिद्धान्तस्य पोषकः एव। मम्मटाचार्यः यद्यपि ध्वनिप्रस्थानपोषकः तथापि अलंकाराणां विरोधाय कदापि तत्परो न दृश्यते। अपितु काव्यलक्षणनिरूपणावसरे तेन उद्घोषितं यत् सर्वत्र तु शालंकारो क्वचित्तु स्फुटालंकारविरहेपि न काव्यत्वहानिः इति। अनेन ज्ञायते यत् काव्येषु अलंकाराणां वैशिष्ट्यं मम्मटाचार्येनापि नूनमेव अङ्गीक्रियते। अतएव काव्यप्रकाशस्य नवमदशमोल्लासयोः सविशेषेण सप्तषष्ठ्यलंकाराणां विवेचनं मम्मटाचार्येण कृतम्। अतएव काव्यप्रकाशस्य नवमदशमोल्लासयोः अलंकाराणां विस्तृतं विवेचनं दृश्यते। यथा च उक्तं मम्मटाचार्येण उपकुर्वन्ति तं शन्तं ये अङ्गद्वारेण जातु चेत् हारादिवदलङ्कारास्ते अनुप्रासोपमादयः। तत्र काव्येषु अलङ्कारतत्त्वस्य त्रिधा स्थितिः प्रदर्शिता मम्मटाचार्येण। तत्र प्रथमा स्थितिः ये वाचकवाच्य लक्षणाङ्गातिशयमुखेन मुख्यं रसं सम्भविनम् उपकुर्वन्ति ते कंठाद्य अंगानाम् उत्कर्षाध्यानद्वारेण शरीरिणोऽपि उपकारका हारादयः इव अलङ्काराः। द्वितीया स्थितिर्वर्तते यत्र तु नास्ति रसः तत्रोक्तिवैचित्र्यमात्रपर्यवसायिनः। तृतीया स्थितिर्भवति क्वचित्तु सन्तमपि नोपकुर्वन्ति। एतासां तिसॄणां स्थितीनाम् उदाहरणान्यपि प्रदत्तानि सन्ति मम्मटाचार्येण काव्यप्रकाशे। रसप्रस्थानपोषको विश्वनाथाचार्यः उत्कर्षहेतवः प्रोक्ता गुणालंकाररीतयः इति प्रतिपादयन् काव्यात्मभूतस्य रसस्य उत्कर्षहेतुत्वेन काव्ये अलंकाराणां महत्त्वं स्वीकरोति। स्वकीयप्रबन्धस्य साहित्यदर्पणस्य च 10मे परिच्छेदे अलंकारान् विस्तरेण विवेचयति। यथा चोक्तम् अलंकारस्वरूपं विश्वनाथेन। शब्दार्थयोरस्थिरा ये धर्माः शोभातिशायिनः रसादीन उपकुर्वन्तो अलंकारास्ते अंगदादिवत्। यथा अंगदादयः शरीरशोभातिशायिनः शरीरिनम् उपकुर्वन्ति तथा अनुप्रासोपमादयः शब्दार्थशोभातिशायिनो रसादेरुपकारकाः अलंकाराः अस्थिरा धर्माः इति नैषां गुणवद् आवश्यकी स्थितिः। अर्थात् गुणाः काव्यस्य स्थिरा धर्माः सन्ति परम् अलंकाराः तु अस्थिरा धर्माः इति विश्वनाथाचार्यस्य मतम्। मम्मटोत्तरवर्तीषु काव्यशास्त्रीयाचार्येषु जयदेवस्य विशिष्टं स्थानमस्ति। असौ अलङ्कारसिद्धान्तस्य पक्षपाती आचार्यो अस्ति इति मन्यते। तन्मते अलङ्काररहितं शब्दार्थयुगलं तथैव अकाव्यत्वप्रयोजकं
यथा उष्णतां विना अनलम अनलम नैव भवितुं शक्नोति। अर्थात अलङ्कारराहित्ये सति काव्यतापि नैव भवितुं शक्नोति। यथा च उक्तं तेन चन्द्रालोकनाम्नि ग्रन्थे अङ्गीकरोति यः काव्यं शब्दार्थावनलङ्कृति असौ न मन्यते कस्मात् अनुष्णम् अनलङ्कृति। अनेन प्रतीयते यद् असौ अलङ्कारसिद्धान्तः समर्थकः पोषकश्च। उत्तरवर्ती काले च विद्याधरेण एकावलीग्रन्थं केशवमिश्रेण अलङ्कारशेखरम् आप्यदीक्षितेन कुवलयानन्दं विश्वेश्वरपर्वतीयेन अलङ्कारकौस्तुभं विरच्य अलङ्कारसिद्धान्तः संवर्धितः परिपोषितश्च। आधुनिकसाहित्यशास्त्रे नैकाः प्रसिद्धाः आचार्याः अभवन्। विराजन्ते च ये काव्येषु अलङ्कारतत्त्वस्य सर्वतोभावेन प्राधान्यं सुविकुर्वन्ति। काव्येषु विच्छितिः अलङ्कारपदार्थेनैव समुत्पद्यत इति आधुनिककाव्यशास्त्रकाराणाम् अस्ति दृढीयसी मान्यता। तेषु आचार्येषु आचार्यदेवाप्रसादद्विवेदिनः स्तम्भभूताः सन्ति। तन्मते अपि अलङ्कारः एव काव्यसर्वस्वं। यथा हि अलम्भावो हि अलङ्कारः तत्सौन्दर्यं तत्कृतोः विभक्तात्मा विभुर्जीव ब्रह्मणोश्चिद्घनो यथा अलङ्कारोऽपि काव्यस्य तथा सौन्दर्यं तत्कृतोः अभिव्याप्य स्थितिस्ताभिर्व्युत्पत्तिभिर्विभुः। आचार्य राधावल्लभ त्रिपाठिनोऽपि स्वग्रन्थे अभिनवकाव्यालङ्कारसूत्रे काव्येषु अलङ्कारतत्त्वस्य महिमा सविशेषेण उपस्थापितः। इत्थं साहित्यशास्त्रे सिद्धान्तेषु अलङ्कारसिद्धान्तस्यास्ति महद्वैशिष्ट्यम् इत्यत्र न कापि विप्रतिपत्तिः न संशयः। सिद्धान्तेऽस्मिन् अलङ्कारस्य काव्यशोभां प्रति जनकत्वम् अङ्गीकृत्य तस्यैव प्राधान्यं प्रतिपादितम् अस्ति। अलङ्कारपक्षस्य आचार्याः अलङ्कृतिरहितं काव्यं चमत्कारहीनम् अङ्गीकुर्वन्ति स्म। अत एव तैः काव्यसर्वस्वम् अलङ्काराः एव उद्घोषिताः। इदानीम् अलङ्कारसिद्धान्तस्य समीक्षा। अलङ्कारप्रस्थानवादिभिराचार्यैः काव्येषु रसस्य प्राधान्यम् उपेक्ष्य अलङ्काराणां प्राधान्यं प्रतिपादितं। भामहेनोक्तम् अलङ्कारेषु सौन्दर्याधायकेषु सत्सु एव शब्दार्थयोः साहित्यं काव्यम् उच्यते। भामहेनोक्तं वनितामुखं सुन्दरमपि भूषणैर्विना यथा न शोभते तथैव सरसमपि काव्यम् अलङ्कारविहीनं न प्रतिभाति। ध्वनिवादिभिरलङ्कारवादिनो बहुधा आक्षिप्यन्ते यत् ते शब्दक्रीडाविलासरताः भ्रमन्ति। अथ च अलङ्कारवादिनः काव्येषु भावप्रवणत्वं वा सरसत्वम् उपेक्षन्ते, तस्य महत्त्वं न गणयन्ति। तेभ्यो अलङ्काराणां चमत्कृतित्वमेव पर्याप्तं, तत्रैव ते विरमन्ति। सूक्ष्मभावेन तत्त्वतो विचार्यमाने ध्वनिवादीनाम् अलङ्कारवादीषु आक्षेपोऽयं न समुचितः। भामहः तु अलङ्कारेभ्यो वक्रोक्तिम् अतिशयोक्तिं वा अनिवार्यरूपेण प्रतिपादितवान्। तस्याभिप्रायो अयम् अन्तर्निहितः आसीत् यत् काव्यत्वं न केवलं शब्दमात्रे नापि च केवलम् अर्थमात्रे सन्निहितं भवति, अपितु शब्दार्थयोर् औचित्यपूर्णे दोषरहिते च साहित्ये निवसति। दण्डी तु सर्वानेव शोभाकरान् धर्मान् अलङ्कारान् आख्यात। तस्याभिप्रायो अत्र न केवलं शब्दार्थचारुत्व हेतुषु अलङ्कारमात्रेषु अनुप्रासरूपकादिषु एव सीमितो बभूव, परन्तु काव्यस्य सर्वाण्येव अङ्गानि रसादीन्यपि तत्र अलङ्कारेषु समावेशितानि। दण्डी तु भर्तुक्तानि सन्धिसंज्ञङ् वृत्तिवृत्त्यङ् लक्षणान्यपि काव्यशोभाकरधर्मत्वाद् अलङ्कारान्तर्गतानि चकार। दण्डी काव्येषु सरसत्वम् अनिवार्यं तत्त्वं जगाद। ध्वनिवादिनां व्यङ्ग्यार्थस्य प्रतीयमानार्थस्य वा तथाविधं विश्लेषणं निरूपणं वा अलङ्कारवादिन आचार्याः कर्तुं न अपारयन्, तथापि ते ध्वनिवादिनां त्रिविधेन व्यङ्ग्यार्थेन वस्तु अलङ्काररसरूपेण परिचिताः निश्चयेन आसन्। त्रयाणामप्येषां व्यङ्ग्यार्थानां समावेशं ते अलङ्कारेषु अकुर्वन्। अलङ्कारवादिनो यतः सर्वानपि काव्यशोभाकरान् धर्मान् अलङ्कारान् स्वीकुर्वन्ति स्म, अतः ते व्यङ्ग्यभूतान् रसान्यपि अलङ्कारान् एव जग्दुः। न केवलम् अनुप्रासोपमादयः एव अलङ्काराः आसन्, अपितु ध्वनिगुणरसरीति नाट्य वृत्त्यादयोऽपि सर्वे धर्माः काव्यशोभाकरत्वाद् अलङ्कारा एव संकीर्तिताः। इत्थं पाठेऽस्मिन् अलङ्कारसिद्धान्तमधिकृत्य
नैके विषयाः विवेचिताः व्याख्याताश्च तेषु अलङ्कारसिद्धान्तस्य प्रवर्तनम्, अलङ्कारतत्त्वस्य परिभाषा, अलङ्कारतत्त्वस्य विकासः, अलङ्कारपक्षपातिनः ये आचार्याः सन्ति यथा भामह, दण्ड्यु, उद्भट, रुद्रट, वामन प्रभृतयः, तेषां सर्वेषाम् आचार्याणां मते अलङ्कारतत्त्वस्य विश्लेषणं व्याख्यानं च किमर्थं ते अलङ्कारसिद्धान्तपक्षपातिनः आचार्याः काव्येषु अलङ्कारतत्त्वस्य प्राधान्यम् अङ्गीकृतवन्तः, किमर्थं ते आचार्याः काव्यस्य आत्मतत्त्वम् अलङ्कारतत्त्वं स्वीकृतवन्तः, एतत् सर्वं पाठेऽस्मिन् मया प्रतिपादितम्। अनेन सह अलङ्कारसिद्धान्तात् इतरे सिद्धान्ताः सन्ति यथा ध्वनिसिद्धान्तः, रससिद्धान्तः, वक्रोक्तिसिद्धान्तः, औचित्यसिद्धान्तश्चेति, तान् सिद्धान्तान् अधिकृत्यपि ये आचार्याः लिखन्ति तेषाम् आचार्याणां मते अपि यथा आनन्दवर्धनस्य मते, मम्मटाचार्यस्य मते, विश्वनाथाचार्यस्य मते, कुन्तकाचार्यस्य मते, काव्यमीमांसाकारस्य मते, भोजराजस्य मते च अलङ्कारतत्त्वस्य किमस्ति वैशिष्ट्यं साहित्यशास्त्रे, का च परिभाषा अलङ्कारतत्त्वस्य, कति अलङ्काराः तैः निरूपिताः, एतत् सर्वं पाठेऽस्मिन् निरूपितम् अस्ति। अनेन निरूपणेन, अनेन व्याख्यानेन अलङ्कारसिद्धान्तस्य प्रवर्तनम् इत्यस्य ज्ञानं भविष्यति इति आशासे। धन्यवादः।